आदित्यवर्णं तमसस्तु पारे तमेवं विद्वानं हृदयः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मये ऋजं ब्राह्मण्यनयन्तः देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणाद्यात् तस्य देवासमृशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्तिनाभ्याप्तम् इष्टं मनीषाणाम् अमं मनीषाणाम् सर्वं मनीषाणाम् तच्छञ्जोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातुमेष्वधिपते सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णाम् श्रियं देवे मम पये श्रीमा देवे तृप्तान् तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहापये श्रियम् चन्द्रां प्रभासां यशसाक्षरन्ते श्रियं लोके देवदुष्टामुदारां तां पद्मनेमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां प्रे आदित्यवर्णे तपसादि जातो वनस्पति तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः उपयतु मां देव सखीश्वरेष्मिन् त्रेत्य वृद्धिं ददातु मे सुप्तिपासामलक्ष्मीम् गन्धद्वारान्तराकर्षान् नित्यपुष्टान् करेषणीम् ईश्वरेण सर्वभूतानां मनसः काममाकोतुं वाचः सत्यमसीमहे पशूनां रूपमन्यस्यामयसि कर्धमेण प्रजा भूतामयि सम्भव कर्धमा मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणे पुष्टिमिश्रलां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदामावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभोदङ्गावो दास्यो अन्विन्देयं पुरुषाणहं जातवेदसे सुनवाम सोमनरातामग्निवर्णान् तपसा ज्वलन्तीं वैरोचने कर्मफले सितरसे नमः अग्ने त्वं पारय नव्य अस्मान् स्वस्तिभिरति दुर्गा।